नमस्ते कैसे हैं आप सब लोग आप सभी को हमारा इस चैनल में स्वागत है तो आज हम जो पाठ करने जा रहे हैं पढ़ने जा रहे हैं वो है श्री मन्यु सूक्तम जो हनुमान जी का वेदोक्त मंत्र है और ये ऋग्वेद से बिलोंग करता है इस मंत्र को सुनने व पढ़ने मात्र से ही आपके जो भी नकारात्मक शक्ति है वो सकारात्मक में परिवर्तन होता है और साथ ही साथ कोई भी प्रकार का अगर आभिचार प्रयोग हो जैसा मारना मोहना स्तंभना उच्चाटना वशीकरण आदि आभिचार प्रयोग जो है किसी का तंत्र बाधा है दृष्टि बाधा है तो ये सब इसको सुनने मात्र से व पढ़ने मात्र से दूर होता है जैसे कि हनुमान चालीसा है बजरंग बाण है हनुमान कवच है तो उसी प्रकार ये भी एक वेदोक्त हनुमान जी का सूक्त है और बहुत ही पावरफुल है तो आप सब हमारे साथ में पढ़ सकते हैं या सुन सकते हैं तो चलिए शुरू करते हैं ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु साक्षात् परब्रह्म ब्रह्म श्री गुरवे नम श्री गुरुभ्यो नम हरि ओ ओ अतुल हेमसैलावदेहं दनुजवनुकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं बातजातं नमामि ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् ॐ यस्ते ए मन्यो विधद्वज्रसायकसह ओजः पुष्यति विश्वमानुषक् सा ह्यामदा समार्यन्त्वया आयुजा सहस्कृते सहसा सहस्वता मन्युरिन्द्रो ओ मन्युरेवा स देवो मन्युरुहोता वरु॑णो जातवेदाः मन्युंविष ईळते मानुषीर्याः पाहि नो मन्यो तपसा सजोषाः अभिईहिमन्यो तव सस्तवीयान्तपसायुजा विजहि शत्रून् अमित्रः वृत्रहा दस्युहा च विश्वावसून्या भरा त्वन्नः त्वं हिमन्यो अभिभूत्योजास्वयं भूर्भामो तिशाहः विश्वचर्षणिःसहृरिः सहावानस्मा स्वो जःपृतना सुधेहि अभागः सन्नपरेतो प्रचेतः तन्त्वामन्यो अक्रतु॒र्जिहिळाहं स्वातनूर्बलदेया आयमेहि अयन्ते ए अस्म्युपमे ह्यर्वाङ्प्रतीचीनः सहुरे विश्वधायः मन्यो ओ वज्रिन्नभिमामामामामामामामामामामामा वदस्यो ओतबोध्यापेः अभिप्रेहि दक्षिणतो भव मेधा आवृत्राणि जङ्घना बभूरि जुहोमिते धरुणं मध्वो अग्रमुभा उपांशुप्रथमापि भाव त्वया आ मन्यो सरथमा हर्षमाणासो तिग्मेशव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरिव मन्यो त्विषितः सहुरे हूत एधि हत्वाय शत्रून्विभजस्ववेद ओजोमिमा नो विमृधो नुदस्व सहस्वमन्यो अभिमा तिमस्मे रुजन्मृणन् प्रमृणन्प्रेहि शत्रून् उग्रन्ते पाजो ओनन्वारुरुध्रेवशी वशन्नयस एकजत्वम् एको ओ बहूनामसि मन्यवीळितो विषं विषं युधये संशिषाधि अकृत्तरुक्त्वया आयुजा वयं घोषं विजयाय कृण्महे विजेशकृदिन्द्र इवा मन्यो अधिपा भवेह प्रियन्ते नामसहुरे गृणीमसि विद्मा तमुत्संयत आबभूथ आभूत्या सहजा सहो त उत्तरम् क्रत्वा नो मन्यो सहमेद्येधिमहाधनस्य पुरुहूत संसृजी संसृष्टन् धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधानाहृदयेषु शत्रवः पराजिता सो अपनिलयन्ताम् धन्वनागधन्वना जिञ्जयेम धन्वना तीव्रास्समदो जयेम धनुशत्रो ओरपकामं कृणोति धन्वना सर्वाः प्रदिशो जयेम शान्तापृथिवी शिवमन्तरिक्षद्यौर्णो देव्यभयन्नो अस्तु शिवादिशः प्रदिश उद्दिशो ओ न आपो ओ विश्वतः परिपान्तु सर्वतः शान्तिश्शान्तिश्शान्तिः आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् हरिः ओ